तद्गतेन मनसा योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। श्री गुरुभ्यो नमः। नमः सभायै। वेणुगोपाल महोदयस्य अनुमत्या सभायाः अस्याः शुभारम्भम् अहं कर्तुम् इच्छामि। महोदय, यदि भवतः आदेशः भवति तर्हि वयम् अग्रे गच्छामः। अग्रे गच्छन्तु महोदय। धन्यवादः। शुभे अस्मिन् सन्दर्भे सर्वेषां कृते अपि संस्कृत अन्ताराष्ट्रीय संस्कृत दिवसस्य हार्दाः शुभाशयाः। शुभे अस्मिन् अवसरे अस्माकं मध्ये उपस्थिताः सन्ति वेणुगोपाल दास महोदयाः। एतेषां विषये वक्तव्यमिति चेत् महोदयः तिरुपति विद्यापीठतः आचार्यपदवीं सम्पादितवान् अस्ति। एवमेव हरिनामामृत व्याकरणस्यापि अध्ययनं वर्षत्रयं यावत् वृन्दावने कृतवान् अस्ति। एवमेव न्यायशास्त्रे अनन्तरं व्याकरणशास्त्रे अपि महोदयस्य पाण्डित्यम् अस्ति एव। वाराणस्यामेव एतेषामपि अध्ययनं महोदयेन कृतमस्ति। महोदयः अत्यन्त पटुः वर्तते संस्कृते इत्यपि अस्माभिः अत्र चिन्तव्यः, अवश्यं वक्तव्यमेव। एवमेव महोदयः षट्सन्दर्भ जीवगोस्वामी द्वारा विरचितः षट्सन्दर्भ नामकः कश्चन ग्रन्थः, तस्मिन् विषये बनारस् हिंदी यूनिवर्सिटीतः PhD अपि कृतवान् अस्ति। विद्यावारिधि उपाधिमपि महोदयः सम्पादितवान् अस्ति इति अस्माकम् अत्यन्तम् एतादृशः विद्वान् महोदयः अस्मासु सद्यः उपस्थितः वर्तते। महोदयस्य इदानीम् आधुनिकस्थितिः इदानीन्तनस्थितिः यदि वयं पश्यामः तर्हि महोदयः भागवत महाविद्यालये अधुना प्राचार्यत्वेन, वृन्दावने एषः विद्यालयः अस्ति, तत्र प्राचार्यत्वेन कार्यभारं सम्पादयति। अनन्तरं तत्र प्राचार्यरूपेण कार्यं करोति। अतः महोदय, भवतः अस्माकम् अत्र अस्मिन् कार्यक्रमे केसी शिक्षा पक्षतः अनन्तरं सर्वेषामपि प्रेक्षकाणां पक्षतः वयमत्र भवतां हार्दं स्वागतं व्याहरामः। महोदय, भवतः अत्र हार्दं स्वागतम्। कार्यक्रमस्य विषये किञ्चित् यदि अहं वक्तुमिच्छामि तर्हि एषः कार्यक्रमः संस्कृतसप्ताहम् आधारीकृत्य 19 दिनाङ्के आरब्धः आसीत्। तत्र 19 दिनाङ्के तावत् तुषारबन्धोपाध्याय महोदयः भागवतविषये अत्यन्तं रमणीयं व्याख्यानं कृतवान्। एवञ्च 20 दिनाङ्के अपि महोदयस्य एव व्याख्यानम् आसीत्। क्षम्यताम्। अपि च ह्यः अपि महोदयस्य नाम किं नाम आसीत्? पारस मेहता जी महोदय, क्षन्तव्यः। पारस मेहता महोदयः शाब्दबोधविषये नैयायिकरीत्या शाब्दबोधः कथं भवति, शब्दपरिमाणस्य परिचयः कथं, शब्दपरिमाणं नाम चत्वारः परिमाणाः नैयायिकैः स्वीक्रियन्ते, प्रत्यक्षानुमानम् उपमान शाब्दः इति। तत्र शब्दपरिमाणविषये तैः सम्यक् सुव्याख्यातम्। अद्य तावत् एतस्याः व्याख्यानमालायाः चतुर्थस्य कुसुमस्य विकसनं जायमानं वर्तते। अस्मिन् सन्दर्भे वेणुगोपालमहोदयः अस्मासु उपस्थितः वर्तते। अतः महोदयस्य हार्दं स्वागतम् अहं केसी शिक्षापक्षतः व्याहरामि। एवञ्च अत्र ये उपस्थिताः सन्ति केसी शिक्षा संस्थापकाः महोदयाः भरतचन्द्र दास महोदयाः, एतेषामपि अस्मिन् सन्दर्भे अहं स्वागतं व्याहरामि।
अन्येपि ये अत्र केसिशिक्षायां शिक्षकत्वेन कार्यरताः सन्ति, ये च केसिशिक्षायां भिन्न प्रत्यक्ष-परोक्षरूपेण सहायताम् आचरन्तः सन्ति, अन्ये च ये प्रेक्षकाः ये अत्र आगताः तेषां सर्वेषामपि कृते पुनः पुनः वाक्कुसुमैः सर्वेषामपि स्वागतं व्याहृत्य कार्यक्रमम् अमुम् अग्रे सारयामः। तत्र तावत् यद्यपि एषः कार्यक्रमः किमर्थम् आरब्धः इति विचारिते सति कार्यक्रमस्य अस्य उद्देश्यं क्षम्यतां, कार्यक्रमस्य अस्य उद्देश्यं श्रवणसंस्कारः अनन्तरं ज्ञानवृद्धिः येन भवेत्, संस्कृत श्रवणेन ज्ञानवृद्धिः यथा भवेत् तथा एतस्य कार्यक्रमस्य आरम्भः चिन्तितः वर्तते। अधिकं समयं न स्वीकृत्य अधुना तावत् वेणुगोपालदास महोदयाय एव पूर्णम् अपि एतं सत्रं महोदयाय दत्त्वा मत् कर्मणः अहं विरमामि। धन्यवादः महोदय, भवताम् अवसरः। धन्यवादः महोदय। भवान् बहु अधिकमेव मम कृते वक्तवन्तः। अहं तावत् पण्डितः नास्मि। अहं इदानीं मम अध्ययनं संस्कृतभाषा आङ्ग्लभाषायां प्रचलति। तो मम पाठनमपि संस्कृतभाषा आङ्ग्लभाषायामेव प्रचलति। अतः मम अभ्यासः बहु लघु अस्ति संस्कृतभाषायां। 3 वर्षत्रयपूर्वमेव अहं काशीतः इतः आगतवान्, वृन्दावनम् आगतवान्। तो तदनन्तरं मम भाषा अभ्यासः सम्यक् न आसीत् और न प्रचलन् अस्ति इदानीमपि। सो भरतचन्द्र महोदयस्य कृपा अस्ति इदानीं। तो तेषां कृपया एव अहम् अत्र अस्मि इदानीं। किञ्चित् प्रयत्नं करोमि, किञ्चित् वक्तुं। भवन्तः सर्वे मम भाषायां यानि कानि त्रुटीनि सन्ति क्षमापयित्वा माम्। अहं लघुबालः अस्ति, तो मम प्रोत्साहं कुर्वन्तु। एतत् विज्ञापनमस्ति, अग्रे अहं गच्छामि। मम विषयम् अद्य अहं मम शोधकार्ये किञ्चित् विषयं स्वीकृत्वा अहं वदामि। प्रथमं भाषा किञ्चित् कष्टम् अस्ति वक्तव्यं। भाषावदने किञ्चित् क्लिष्टता अस्ति, कष्टमस्ति। इतोपि विषयमपि किञ्चित् जटिलमस्ति। परन्तु किञ्चित् प्रयासं करोमि। प्रथमतः वयं किञ्चित् मङ्गलाचरणं कृत्वा अग्रे गच्छामः। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमती भक्तिवेदान्तस्वामिन्निति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे। मम संप्रदायः अस्ति गौडीय संप्रदायः। अत्र केसी शिक्षायां बहवः बहु संप्रदायतः जनाः सन्ति। तदर्थं मम विषयं एतत् संप्रदाये बहूनि ग्रन्थानि सन्ति। अस्माकं षड्गोस्वामिनः बहवः ग्रन्थाः लिखितवन्तः। बृहत् ग्रन्थान् लिखितवन्तः। तत्र श्रीलजीवगोस्वामी प्रमुखः आसीत्। प्रमुखः इत्युक्ते सः पूर्वं 500 वर्षाणि पूर्वं ते आसीत्। सः बहु विद्वान् आसीत्।
वैष्णव समाजे ते बहु प्रतिष्ठाम् और बहु आदरं प्राप्तवन्तः। अन्याः ये अन्ये अन्ये ये जनाः सन्ति, अन्य संप्रदाय वैष्णव संप्रदाय जनाः भक्ताः, ते अपि बहु आदरं दत्तवन्तः तेषां कृते। तेषां ग्रन्थम् एव एकः अस्ति, षट् सन्दर्भाः। षट् सन्दर्भः इत्युक्ते षट् सन्दर्भाः मिलित्वा षट् सन्दर्भः इति कथ्यन्ते। तस्य अपरं नाममपि अस्ति। अपरं नामं भागवतसन्दर्भः अस्ति। सन्दर्भः प्रथमं सन्दर्भस्य अर्थं जानीमः वयं जानीमः अर्थं। सन्दर्भः किम् इत्युक्ते किं? सन्दर्भः इत्युक्ते गूढार्थस्य प्रकाशश्च सारोक्तिश्रेष्ठता तथा नानार्धवत्वं वेद्यत्वं सन्दर्भः कथ्यते बुधैः। सो सन्दर्भः इत्युक्ते गूढार्थस्य प्रकाशश्च गूढार्थस्य प्रकाशश्च। सन्दर्भः इत्युक्ते एकः ग्रन्थः किं करोति, तत् मूलग्रन्थस्य गूढार्थस्य प्रकाशः। तत् किं करोति? तत् सन्दर्भः इत्युक्ते कोऽपि ग्रन्थः सन्दर्भः किमपि ग्रन्थं कृते सन्दर्भः भवितुम् अर्हति। तो इदानीम् एतत् षट् सन्दर्भः कस्य कृते सन्दर्भः भवति? भागवतस्य कृते सन्दर्भः। तदर्थम् एतत् भागवतसन्दर्भः इति कथ्यन्ते। सन्दर्भः इत्युक्ते किं? गूढार्थस्य प्रकाशः। तत् इत्युक्ते किं? मूलग्रन्थस्य गूढ अर्थाः ये सन्ति तान् सर्वान् एतत् सन्दर्भः प्रकटयति। इत्युक्ते भागवत सन्दर्भः किं करोति? भागवतस्य गूढ अर्थाः ये सन्ति तान् सर्वान् एतत् प्रकटयति, प्रकाशयति। एकः कार्यं गूढार्थस्य प्रकाशश्च। नेक्स्ट अनन्तरं किं? गूढार्थस्य प्रकाशश्च नानार्धवत्वं। गूढार्थस्य प्रकाश सारोक्तिश्रेष्ठता तथा। सारोक्तिः, सार उक्तिः, मूलग्रन्थस्य सार उक्तिः किमपि भवति तत् अपि एतत् सन्दर्भः, एषः सन्दर्भः प्रकाशयति। सारोक्तिश्रेष्ठ नानार्धवत्वं वेद्यत्वं। नानार्धवत्वं मूलग्रन्थे ये नानार्थाः सन्ति तान् सर्वान् एतत् सन्दर्भः, एषः सन्दर्भः प्रकाशयति। इतोपि किं करोति? वेद्यत्वं। मूलग्रन्थस्य यः विषयः अस्ति अवश्यं गन्तव्यः, अवश्यं ज्ञातव्यः विषयः किमपि अस्ति तदपि सन्दर्भः प्रकाशयति। सन्दर्भः इत्युक्ते एतद् भवति। तो अतः यः कोऽपि अपि यदि सम्यक् रूपेण भागवतं पठितुम् इच्छति चेत् किं करणीयं? तेन सन्दर्भः अवश्यं पठितव्यं। पठितव्यः, अवश्यं सन्दर्भः पठितव्यः, भागवतसन्दर्भः पठितव्यः। एतद् भवति। इदानीं किञ्चित् अग्रे गच्छामः। सन्दर्भः इत्युक्ते तस्य परिभाषा, तस्य अर्थः वयं ज्ञातवन्तः। इदानीम् अग्रे गत्वा सन्दर्भाः कति भवन्ति? षट् सन्दर्भः अहं पूर्वमेव उक्तवान्। भागवतसन्दर्भः इत्युक्ते षट् सन्दर्भः। षट् सन्दर्भानि तत्र षट् सन्दर्भाः सन्ति। षट् सन्दर्भाः के? प्रथमः श्रीतत्त्वसन्दर्भः, द्वितीयः श्रीभगवत्सन्दर्भः, तृतीयः श्रीपरमात्मसन्दर्भः, चतुर्थः श्रीकृष्णसन्दर्भः, पञ्चमः श्रीभक्तिसन्दर्भः, षष्ठः श्रीप्रीतिसन्दर्भः। षट् सन्दर्भाः एते तान् सर्वान् मिलित्वा षट् सन्दर्भः इति अपि कथ्यते। प्रथमं वयं तत्त्वसन्दर्भस्य विषयं किञ्चित् ज्ञातुं प्रयासं कुर्मः। तत्त्वसन्दर्भः, तत्त्वसन्दर्भस्य विषयः किम् अस्ति, कः अस्ति? तस्य
षट्सन्दर्भस्य विषयः यदि कोऽपि पृच्छति चेत् तत्र किं दत्तं, श्रीजीवगोस्वामिना किं तत्र किं लिखितं तद् तत्त्वसन्दर्भः प्रथमः तत्त्वसन्दर्भे प्रथमं श्रीमद्भागवतस्य प्रामाण्यं निरूपितमस्ति। सर्वशास्त्रेषु सर्वप्रमाणेषु चक्रवर्तिः प्रमाणः। चक्रवर्तिप्रमाणः किमस्ति? श्रीमद्भागवतम्। श्रीमद्भागवतं सर्वग्रन्थेषु अपि उच्चग्रन्थः, श्रेष्ठग्रन्थः भवति। तत् कथं भवति? कोऽपि अस्मिन् जगति यदि पारमार्थिकविषयं ज्ञातुम् इच्छति चेत्, पारमार्थिकविषयं सम्यक् रूपेण ज्ञातुम् इच्छति चेत् तस्य कृते किं सर्वश्रेष्ठप्रमाणः भवति? तत् श्रीमद्भागवतं भवति। कथं भवति? तत् सोपानक्रमेण बहु सम्यक् रूपेण श्रीतत्त्वसन्दर्भे श्रीलजीवगोस्वामी द्वारा निरूपितम् आसीत्। अत्र तत्त्वसन्दर्भे प्रथमं द्वे खण्डे सन्ति। अत्र प्रथमं किं? प्रथममस्ति प्रमाणखण्डं, द्वितीयमस्ति प्रमेयखण्डं। प्रमाणखण्डे श्री भागवतस्य श्रेष्ठप्रमाणत्वं निरूपितम्। प्रथमं श्रीलजीवगोस्वामी प्रमाणविचारं करोति। श्रीलजीवगोस्वामी इनः अनुसारेण प्रमाणाः 10 सन्ति। 10 प्रमाणानि स्वीकृत्य 10 प्रमाणानि स्वीकृत्य सः विचारं करोति। के तानि प्रमाणानि कानि सन्ति यदि पृच्छति चेत्, प्रथमं प्रत्यक्षप्रमाणं, द्वितीयम् अनुमानप्रमाणं, तृतीयं शब्दप्रमाणम्, अनुमिति, उपलब्धि, अर्थापत्ति, ऐतिह्य, आर्ष, संभव, अभाव, एतानि 10 प्रमाणानि सन्ति। तत्र प्रथमं किं करोति? तत्र सः, मैं बहु संक्षेपरूपेण वदामि, किमर्थम् अत्र बहु समयं नास्ति। विषयः बहु गम्भीरः, विस्तारः भवति। केवलम् अहं किञ्चित् रुचिम् उत्पादयितुं प्रयत्नं करोमि। तत्त्वसन्दर्भस्य पाठनं किं करणीयम् इति जनाः बहवः कृते एतत् शङ्का भवति। किं? तदर्थम् अहं किञ्चित् अद्य विचारं करोमि। तो अन्तः न गत्वा उपरि एव किञ्चित् वदामि। तो तत्र 10 प्रमाणानि सन्ति। 10 प्रमाणेषु शब्दप्रमाणः एव सम्यक् अस्ति। सम्यक् इत्युक्ते किं? शब्दप्रमाणमेव बहु श्रेष्ठप्रमाणः। किमर्थम्? अन्यप्रमाणानि कानि सन्ति? अन्यप्रमाणानि तानि सर्वाणि अपि दोषपूरितानि भवन्ति। किमर्थं? तत्र किञ्चित् विचारं करणीयम्। सर्वेपि जनाः दोषचतुष्टयेन ग्रस्ताः सन्ति। तो के दोषाः ते? तो प्रथमः कर्णापाटवः। अस्माकम् इन्द्रियाणि सम्यक् न भवन्ति। सम्यक् न भवन्ति इत्युक्ते इन्द्रियेषु दोषाः सन्ति। इन्द्रियेषु दोषानि सन्ति। तो ते प्रथमः कर्णापाटवः,
तदा अनन्तरं किं भवति, कर्णापाटवतः भ्रमः भवति। भ्रमः अनन्तरं भ्रमः भ्रमः भ्रमतः प्रमादः, प्रमादतः विप्रलिप्सा। एतत् एतानि एते चत्वारः दोषाः सर्वेषु जनेषु भवन्ति एव। तदर्थं प्रत्यक्षप्रमाणम् अनुमानप्रमाणं द्वे अपि दोषपूरितानि सन्ति। द्वे अपि। किमर्थं प्रत्यक्षप्रमाणमित्युक्ते, प्रमाणमित्युक्ते किं? प्रमाकरणम् इति प्रमाणम्। यः प्रमां जनयति सः प्रमाणं, तत् प्रमाणं। यत् सम्यक् ज्ञानं जनयितुं शक्नोति तत् यथार्थज्ञानं। सम्यक् ज्ञानमित्युक्ते यथार्थज्ञानं। यथार्थज्ञानं यत् सम्यक् रूपेण जनयितुं शक्यते तत् प्रमाणं भवति। अत्र प्रत्यक्षप्रमाणमित्युक्ते किं? प्रत्यक्षप्रमाणम् इन्द्रियसन्निकर्षजन्यं ज्ञानं प्रत्यक्षज्ञानम्। इन्द्रियाणां विषयानां सन्निकर्षः। तत् सन्निकर्षेण ज्ञानं तत्र उत्पाद्यते। इन्द्रियेषु दोषानि सन्ति, ततः प्रत्यक्षप्रमाणमपि दोषपूरितं भवति। एतदर्थं बहु विचारं कृतवान्। सर्वसंवादिनी इति टीका अपि अस्ति। तत्त्वसन्दर्भस्य कृते तैः श्रीजीवगोस्वामी महोदयैः एव लिखितमस्ति, सर्वसंवादिनी इति टीका। तदपि तत्र बहु सम्यक् रूपेण प्रत्यक्षप्रमाणस्य दोषत्वं सम्यक् रूपेण निरूपितम् आसीत्। ततः अनुमानप्रमाणस्यापि दोषपूरित्वमपि तत्रापि निरूपितम् आसीत्। अनन्तरं शब्दमित्युक्ते किं? शब्दमित्युक्ते भ्रमादिदोषरहितः वचः शब्दः। भ्रमादिदोषरहितः वचः शब्दः। तत् किं भवति? भ्रमादिदोषरहितः शब्दः सः कः भवितुम् अर्हति? भ्रमादिदोषरहितः। यत्किमपि भवान् वदति किमपि शब्दं, तत् भ्रमादिदोषरहितः इति वक्तुं शक्नोति वा? न शक्नोति। तो तदर्थमपि बहु विचारं कृतवान्। तस्य विचारं करणार्थं 50 घण्टाः आवश्यकाः सन्ति। 50 hours। केवलम् अहम् उपरि एव वदामि। अनन्तरं शब्दः इत्युक्ते किमस्ति? भ्रमादिदोषरहितः वचः शब्दः। सः कः भवितुम् अर्हति? सः कः? सः वेदः। किमर्थं वेदमेव? अन्यः कथं न भवति? तस्य विचारमपि बहु सम्यक् रूपेण कृतम् अत्र सर्वसंवादिन्याम्। अनन्तरं किं कृतवान्? अनन्तरं वेदस्य निरूपणं कृतं। वेदः एव दोषरहितं प्रमाणं भवति इति निरूपितम्। तदनन्तरं
वेदाः इदानीं सरल सामान्य रूपेण न प्रचलन्ति। बहु अंशं वेदस्य बहु अंशम् इदानीं लुप्तः बहूनि अंशानि लुप्ताः सन्ति। बहवः अंशाः लुप्ताः सन्ति इदानीं। वेदस्य अर्थः अपि अन्य ऋषि मुनयः अपि विचारं कृतवन्तः वेदे कृत्वा भिन्न भिन्न अर्थाः दत्तवन्तः। गौतम ऋषिः वेदान् स्वीकृत्य न्यायसिद्धान्तं दत्तवान्। इतोपि कपिलमुनिः किं कृतवान्? वेदम् अधिकृत्य सः सांख्य सिद्धान्तं दत्तवान्। अन्याः तेपि सर्वः जानन्ति एव। कपिलमुनिः कणादः वैशेषिक सिद्धान्तम्, इतोपि जैमिनि पूर्वमीमांसः, शिला व्यासदेवः तैः उत्तरमीमांसा इत्युक्ते वेदान्तं दत्तं, तेन दत्तं, तैः दत्तं। तो अतः बहवः ऋषयः भिन्न भिन्नाः अर्थाः दत्तवन्तः वेदान् अधीत्य। अतः किं करणीयं? वयं किं अस्माभिः किं ग्रहणीयं तदपि वयं निश्चितं करणीयम्। इतोपि वेदाः सम्यक् रूपेण अपि वयं न प्राप्तवन्तः, वेदान् सम्यक् रूपेण वयं न प्राप्तवन्तः। अतः एकः मार्गः अस्ति, तत् किमस्ति? पुराण इतिहासाः वेदस्य वेदस्य अर्थान् सम्यक् रूपेण दत्तवन्तः। इतिहासपुराणाभ्यां वेदं समुपबृंहयेत्। इतिहासपुराणाभ्यां वेदं समुपबृंहयेत्। इतिहासपुराणाभ्यां वेदं सम्यक् रूपेण विस्तारितं, वेदस्य अर्थः विस्ताररूपेण विचारितः। अतः इतिहासपुराणौ एव अस्माकं कृते प्रमाणरूपेण भवन्ति। तदर्थम् इतिहासपुराणेषु अपि एकः समस्या अस्ति। किमस्ति? इतिहासपुराणेषु वेदस्य अर्थं कथं विस्तारयन्ति? इतिहासपुराणाः कथं विस्तारयन्ति? कथं भवितुमर्हति? एतत् इतिहासपुराणस्य इतिहासपुराणयोः वेदत्वं कथं स्थापितं तदपि श्रीलजीवगोस्वामिना दत्तमस्ति अस्मिन् ग्रन्थे। इतिहासपुराणानि अपि द्वे अपि द्वयोः अपि वेदत्वं भवति एव। इतिहासपुराणः पञ्चमवेदम् इति कथ्यन्ते। वेदाः कति सन्ति? पञ्चवेदाः सन्ति। वेदाः चत्वारः नास्ति, एतत् भ्रम अस्ति। एतत् केवलं भ्रम अस्ति। पञ्चवेदाः किं प्रमाणं? भवान् श्रीमद्भागवतं ग्रन्थे व्यासदेवेन दत्तमस्ति। भवान् तत्र द्रष्टुं शक्नोति। इतोपि कथम् इतिहासपुराणाः पञ्चमवेदाः भवन्ति? अस्माकं
शङ्कराचार्यः शङ्कराचार्येण पुराणयोः वेदत्वं न स्वीकृतमस्ति। वेदत्वं न स्वीकृतम् इत्युक्ते अद्य अस्माकं पार्श्वे यानि इतिहासपुराणानि सन्ति, पुराणानि 18 पुराणानि सन्ति, सः तानि ग्रन्थानि न मन्यन्ते। मन्यन्ते इत्युक्ते सः एतानि ग्रन्थानि ग्रन्थानां वेदत्वं न स्वीकुर्वन्ति। सः वदति यानि पुराणानि सन्ति ते चतुर्वेदेषु एव भवन्ति। 18 पुराणानि कल्पितानि इत्युक्ते 18 पुराणानि इदानीं यानि पुराणानि भवन्तः सर्वे पश्यन्ति ते सर्वे केवलं कल्पितानि। तेषां वेदत्वमपि न स्वीकुर्वन्ति। सः वदति यानि इतिहासपुराणानि सन्ति ते चतुर्वेदेषु एव भवन्ति इति वदन्ति। परन्तु वास्तवं किं भवति? वास्तवम् एतद् भवति 18 पुराणानि यानि सन्ति ते चत्वारः वेदाः सन्ति, तेभ्यः भिन्नाः एव। 18 पुराणानि तेभ्यः भिन्नाः एव। 18 पुराणानि अपि पञ्चमवेदः। एतत् विषयं निरूपितं बहु सम्यक् रूपेण। अतः यदि शङ्कराचार्यस्य किम् अभिप्रायमस्ति? शङ्कराचार्यस्य अभिप्रायः एतद् भवति, सः वदति, सः श्रीमद्भागवतस्य प्रामाण्यम् और अन्य पुराणानां प्रामाण्यं स्वीकर्तुं न इच्छन्ति। ततः सः वदति एतानि पुराणानि सर्वाणि अपि वेदात् भिन्नानि सन्ति इति मन्यन्ते। एतदेव खण्डितमस्ति तत्र। 18 पुराणानि अपि तेषामपि वेदत्वं भवति, इतोपि वेदात् भिन्नमपि भवति, भेदाभेदसम्बन्धः भवति। ते वेदाः एव, पञ्चमवेदः वेदत्वमस्ति। इतोपि किं भवति? ते चतुर्भ्यः वेदेभ्यः अपि भिन्नानि भवन्ति। कथं भिन्नानि भवन्ति? तत्र 18 पुराणेषु स्वरक्रम नास्ति। स्वराणि उदात्त अनुदात्त स्वरित इति भिन्नत्रयाः भवन्ति। अनुदात्त उदात्त तत् स्वरक्रम न भवति। अतः 18 पुराणाः चतुर्वेदेभ्यः भिन्नाः सन्ति। तद्दृष्ट्या भिन्नाः सन्ति। इतोपि वेदाः अपि कथं वक्तुं शक्नोति? ते तानि सर्वाणि 18 पुराणानि एकः यजुर्वेदतः एव विभक्तुं कृतवान्। श्रील व्यासदेवः किं कृतवान्? प्रथमम् एकः वेदः एव भवति। तत् किम् अस्ति? यजुर्वेदः। यजुर्वेदतः 4 वेदाः विभजितं कृतं श्रील व्यासदेवेन। किं दृष्ट्या तत् कृतवान्? सः यज्ञकर्मः अस्ति। वेदकर्म यज्ञकर्म इत्युक्ते चातुर्होत्रकर्मे चत्वारि कर्माणि सन्ति।
होतृकर्म, उद्घातृकर्म, औद्घातृकर्म, औद्घातृकर्म, ब्रह्मकर्म, होता, कर्म, कर्म, चत्वारः वेदकर्मे, यज्ञकर्मे, यज्ञे चत्वारः होतारः सन्ति, चत्वारः होतारः सन्ति। हरे कृष्ण। स्थगितं भवति महोदय। हरे कृष्ण। हरे कृष्ण। श्रूयते वा? एकनिमिषः। आम्, न श्रूयते, मुखः अस्ति अन्म्यूट्। आमां, किञ्चित् स्थगितः भवति। चत्वारः होत्रः कार्यक्रमः, अग्निहोत्रः न, इतोपि एकनिमिषं करोमि। एकनिमिषः, क्षम्यताम्। इदानीं चत्वारः होतारः सन्ति यज्ञकर्मे। सो तान् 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 कर्माणि तानि कर्माणि दृष्ट्वा एव श्रीलव्यासदेवः यजुर्वेदतः प्रथमं चत्वारः वेदाः विभक्तवान्, चतुर्वेदान् विभक्तवान् यजुर्वेदतः। ततः आख्यानि उपाख्यानि सन्ति। सो तान् नीत्वा, उपाख्यानि सन्ति, तान् नीत्वा वेदं अष्टादश पुराणानि कृतवन्तः। अष्टादश पुराणानि एकशतं शतकोटि श्लोकाः सन्ति अष्टादश पुराणेषु। ततः केवलं चतुर्लक्षाणि श्लोकानि नीत्वा चतुर्लक्षान् श्लोकान् नीत्वा एव अष्टादश पुराणानि कृतवान्। अतः भवान् पश्यतु, अत्र किं यजुर्वेदतः एव अष्टादश पुराणानि, प्रथमम् एकः एव वेदः अस्ति, ततः एव अष्टादश पुराणानि अपि नीतवान् श्रीलव्यासदेवः। नीत्वा विभाजनम् अष्टादश विभाजनं कृतवान्। ततः अतः एव श्रीलजीवगोस्वामी वदति, अष्टादश पुराणानि अपि तेषामपि वेदत्वम् अस्ति एव। ते चत्वारः वेदाः ततः भिन्नाः एव सन्ति। किन्तु शङ्कराचार्यः किं वदति? अष्टादश पुराणानि वेदतः नास्ति, केवलं ते यानि कानि अष्टादश पुराणानि सन्ति ते चतुर्षु वेदेषु एव सन्ति इति वदति। तद् न स्वीकरणीयम्। तदर्थं बहु सम्यक् रूपेण अनेकानि प्रमाणानि नीत्वा बहु सम्यक् रूपेण शिलजीवगोस्वामिना कृतम् अस्ति अत्र निरूपणम्। अतः पर्यन्तं पुराणेषु अपि
कः पुराणः श्रेष्ठः पुराणः तत् श्रीमद्भागवतम् एव अस्ति इति तदपि निरूपणं कृतवान् अत्र। एतत् प्रमाणखण्डमस्ति। इतोपि श्रीमद्भागवतं गायत्री रूपमस्ति। श्रीमद्भागवतं गायत्री मन्त्रेण आरभ्यते, ततः गायत्री मन्त्रेण समाप्यते। तत्र श्रीमद्भागवते प्रथमं किमस्ति जन्माद्यस्य यतो अन्वयात् एतत् साक्षात् गायत्री मन्त्रः एव भवति इति सम्यक् रूपेण तत्रापि निरूपितम् अग्निपुराणतः। अन्तः अपि उपसंहारः अपि गायत्री मन्त्रेण एव कृतं श्रील वेदव्यासेन। अतः उपक्रम उपसंहार न्यायेन ग्रन्थस्य मूलविषयं किं भवति, गायत्री मन्त्रस्य एव विस्तारम् अस्ति अत्र इति अपि तत्र निरूपितमस्ति। अतः गायत्री मन्त्रः एव सर्वमन्त्रान् कृते मूलमन्त्रः भवति, समस्त वेदज्ञान कृते मूलमन्त्रः भवति। अतः तत् एव अतः सर्वग्रन्थेषु अपि श्रेष्ठः ग्रन्थः श्रीमद्भागवतम् एव भवति इति अपि तत्र निरूपितम्। इतोपि अनेक भागवतकृते बहवः विषयाः तत्र पाठितमस्ति शिला जीवगोस्वामिना। तस्य विषयः श्रीमद्भागवतस्य विषयः किं भवति, तत् विषयः श्रीकृष्णः एव श्रीमद्भागवतस्य विषयः। अतः श्रीकृष्णः एव सर्वशास्त्रेषु प्रमाणस्य सर्वश्रेष्ठं प्रमाणं किं भवति, भागवतं। तस्य विषयः कः, श्रीकृष्णः। तदपि निरूपितम् अत्र अस्ति। श्रीमद्भागवतस्य विषयः श्रीकृष्णः एव इति शिल वेदव्यासेन निरूपितमस्ति। कथं निरूपितं, श्रीमद्भागवतस्य वक्ता कः भवति, वक्ता अस्ति शिल सुखदेव गोस्वामी वक्ता। इतोपि श्रीमद्भागवतस्य ग्रन्थकर्ता कः भवति, श्री वेदव्यासः। द्वयोः अपि हृदय परिशीलनेन द्वयोः हृदयं परिशीलनं कृत्वा श्रीजीवगोस्वामी अत्र विषयस्य निरूपणं कृतवान्। विषयः श्रीकृष्णः एव इति सम्यक् रूपेण तत्र कृतवान्। एतदपि ततः पर्यन्तं तत् विषयः श्रीकृष्णः वदन्ति तत्तत्त्वविदस्तत्त्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवान् इति शब्दते। तत् विषयं सः विषयः श्रीकृष्णः कीदृशेन उपासकेन दृश्यते, कीदृशेन दृश्यते, तदपि सः कः उपासकः, कोऽपि उपासकः तत्त्वम् इत्युक्ते श्रीकृष्णः तं ब्रह्मरूपेण पश्यति। कोऽपि अन्यः उपासकः परमात्मरूपेण पश्यति। कः अन्यः यथार्थरूपेण वा पूर्णरूपेण भगवान् इति पश्यति। तो अतः श्रीकृष्णः कथं ब्रह्म भवति, श्रीकृष्णः कथं परमात्मा भवति, श्रीकृष्णः कथं भगवान् अस्ति, एतदपि अन्य संदर्भेषु विस्ताररूपेण कृतमस्ति। तो तादृशेन विषयनिरूपणं प्रथमेषु चतुर्ग्रन्थेषु निरूपणमस्ति। इत्युक्ते तत्त्वसन्दर्भः, भगवत्सन्दर्भः, परमात्मसन्दर्भः, श्रीकृष्णसन्दर्भः, चत्वारः सन्दर्भाः। तेषां विषयं किं भवति, श्रीकृष्णः कथं ब्रह्म, श्रीकृष्णः कथं
परमात्मा श्रीकृष्णः कथं भगवान् भवति इति तत्र सम्यक् रूपेण निरूपणं कृत्वा श्रीमद्भागवतस्य अभिधेयः किम् अस्ति, श्रीमद्भागवतेन तस्य पाठकः, तस्य तस्य पाठकः कृते किम् उपदेशः कृतं, श्रीमद्भागवतं कृत्वा किं करणीयं, श्रीमद्भागवतस्य अभिधेयविषयः किम्, अभिधेयं किं, तदपि निरूपणमस्ति। तद् भक्ति अस्ति, तत् सा भक्ति अस्ति, सा भक्तिः, तदपि भक्तिं कृत्वा किं प्राप्तव्यं, तत् प्रीतिः अस्ति, कृष्णप्रीतिः, कृष्णप्रेमः। सो तत्र भक्ति संदर्भे किं कृतं, श्रीमद्भागवतस्य अभिधेयं भक्ति इति निरूपितम्। अनन्तरं प्रीति संदर्भे श्रीकृष्णे भक्तिं कृत्वा किं प्राप्तव्यं, श्रीकृष्णस्य प्रीति, प्रेम, तदपि निरूपितं प्रीति संदर्भे। तादृशरूपेण ये षट् संदर्भाः, एते षट् संदर्भाः प्रचलन्ति, तेषां विषयः एतद् भवति। इदानीं 10 निमिषाः एव अवशेषाः सन्ति। इदानीं अहं किञ्चित् कश्चन कोऽपि प्रष्टुं शक्नोति, किञ्चित् वक्तुं शक्नोति, पृच्छतु किमपि, यदि प्रश्नाः ये प्रश्नाः सन्ति चेत् पृच्छतु। हरे कृष्ण। नास्ति अस्ति चेत् एकनिमिषम् अहं सर्वेषां कृते अन्म्यूट् करोमि। इदानीं कर्तुं शक्यते, एकनिमिषः। न कर्तुं शक्यते वा? निःशब्दं कर्तुं शक्यते वा? एकनिमिषं सेट्टिङ्ग् अस्ति। इदानीं Hare Krishna. हरे कृष्ण। That was a very wonderful lecture. Even I'm like, you have aroused the curiosity, Prabhuji, to read Shat Sandarbha. I'll definitely read it someday, and Krishna will allow. I will definitely read it. Because of the internet issue, I missed on one part of the lecture. Like Yes, you madam. were explaining the difference and the similarity between the Vedas and the Puranas, and what are the similarities. I have understood the differences because the Puranas do not have Anudat and the उदात्त अनुदात्त स्वरित इति Anudat, स्वरक्रम नास्ति तत्र। yeah, there is no swara of these. So what is the similarity between the two? Similarity is तो ये पुराणानि इतोपि अन्य चत्वारः वेदाः, ते सर्वान् वेदव्यासः कुतः नीतवान्? एकः वेदः यजुर्वेदतः एव नीत्वा विभाजनं कृतवान्। अतः ते सर्वे अपि वेदाः एव सन्ति। एतादृशरूपेण वेदत्वं सर्वत्रापि अस्ति, तादृशेन समानं भवति। स्वरक्रमदृष्ट्या भेदमपि अस्ति, अभेदमपि अस्ति, अभेदः अपि अस्ति, तत्र भेदः अपि अस्ति। एतत् एकनिमिषम् अहम् इतोपि वक्तुं शक्नोमि। अपौरुषेयत्वमपि अस्ति अत्र। ते सर्वे वेदाः पुराणानि ते सर्वाणि अपि सर्वान् ते भगवतः एव निःसृतः, भगवतः निश्वासतः एव अत्र आगतवन्तः। अतः तत्र अपौरुषेयत्वरूपेण, अपौरुषेयत्वं सर्वेषु अपि भवति एव, तादृशरूपेण अपि तत्र अभेदम् अस्ति। अत्र एकः उक्तिः अस्ति,
मार्जन्यनि श्रुतितः एकः उद्धृतः अस्ति मन्त्रः। एवं वा अरे अस्य महतो भूतस्य निश्वसितम् एतद् यद् ऋग्वेदो यजुर्वेदः सामवेदो अथर्वाङ्गीरसः इतिहासः पुराणम्। महतः भूतस्य अत्र किं विषयमस्ति? निश्वसितम् एतत्, निश्वसितम् एतत् किं किं? ऋग्वेदः यजुर्वेदः सामवेदः अथर्व अंगीरस इतिहास पुराणं, ते सर्वे अपि भगवतः एव निःसृताः, भगवता निःसृताः ते। अतः अपौरुषेयत्वं ते तत्र सन्ति। तादृशरूपेण अपि अभेदमस्ति, प्रमाणं तदस्ति। Thank you. Thank you so much. अन्ये कोऽपि वक्तुम् इच्छति चेत् हस्तम् उत्तोलयन्तु कृपया। इदानीं वक्तुं शक्यते अन्म्यूट् कृत्वा स्वतः एव। किञ्चित् किञ्चित् वदन्तु। क्षन्तव्यः महोदय, काचित् जिज्ञासावशात् पृच्छामि तावदेव। कश्चन नाम मम कृते षट्सन्दर्भ इति विषयः पूर्णतया नूतनः अस्ति। इतोपि नाम कदापि इतः पूर्वम् एतद्विषये मया न श्रुतमपि आसीत्। प्रथमतः एषः विषयः अत्र विचारितः अस्ति, नाम श्रूयमाणः अस्ति मया। नाम अस्तु, वेदानाम् अपौरुषेयत्वं तु अस्माभिः सर्वदा बहुधा श्रुतमेव अस्ति। पुराणानाम् अपौरुषेयत्वविषये काचित् जिज्ञासा आसीत्। अपि च अस्तु, तेषां वेदत्वं स्वीकर्तुं शक्यते इत्यपि महोदयेन उक्तं, भवद्भिरुक्तमेव। वेदत्वम् इत्युक्ते कथञ्चित् महर्षि वेदव्यास नाम यथा अपौरुषेय इति यदि अस्माभिः वक्तव्यं, पुरुषेण निर्मितं यद्नास्ति तद् अपौरुषेयः इति तत्र व्याख्यानं वयं कर्तुं शक्नुमः। अपौरुषेयः नाम पुरुषभिन्नम् अपौरुषेयः, पुरुषभिन्नः अपौरुषेयः इति। तत्र तावत् काचित् कथा अस्माकं प्रसिद्धा कथा वर्तते। महर्षि वेदव्यासः उक्तवान्, भगवान् श्रीगणेशः तद् लिखितवान्। भगवद्विषयेऽपि तदा तदा अस्माभिः नाम सर्वेषु अपि पुराणेषु यदा वयं गणेशलिखित, व्यासविरचित, गणेशलिखित इत्यादि काव्येषु अपि अस्माभिः तत्र श्रूयते, पठ्यते च। तर्हि कथम् एतस्य अपौरुषेयत्वं नाम तद्विषये काचित् जिज्ञासा अस्ति। पुनः कृपया एतद्विषये यदि वदति तर्हि। बहु सम्यक् प्रश्नः अस्ति भवतः। अहं प्रयासं करोमि। तत्र श्रीवेदव्यासेन लिखितं, गणेशेन लिखितं एतानि वचनानि वयं श्रुतवन्तः बहुकालपर्यन्तं वयं श्रुतवन्तः। एतदपि सम्यक् एव अस्ति। लिखितवन्तः, किं लिखितवन्तः? तेषां मत्यानुसारेण लिखितवन्तः नास्ति। यत्किमपि शब्दब्रह्मरूपेण अस्ति, यत्किमपि अनादिकालतः भवति, तदेव केवलं लिखितबद्धं कृतमस्ति। नास्ति स्वमत्या किमपि चिन्तनं कृत्वा लिखितं नास्ति। तत्र केवलं यत्किमपि अस्ति अनादिकालतः तथैव केवलं लिखितबद्धं कृतम्। अपौरुषेयत्वम् इत्युक्ते किं? पुरुषस्य दोषादि रहितम् अपौरुषेयं, पुरुषेण न पुरुषस्य मत्या न कृतं। पुरुषस्य दोषाः तत्र दोषाणि न भवन्ति, तदेव अपौरुषेयम्। अतः अत्र वयं सर्वे पश्यन्ति, पुराणेषु अपि एकमपि कथा श्रीलवेदव्यासमत्या कपोलकल्पितं नास्ति। अनादिकालतः किमपि प्रचलन् अस्ति तदेव लिखितं। तादृशेन एव कल्पे प्रतिकल्पे अपि तादृश एव यत्किमपि कथा अस्ति, या काचित् कथा अस्ति,
या काञ्चित् कथा अस्ति तादृशेन एव तत्र लीला भवति। लीला कृष्णलीला अस्ति, कृष्णलीलाः तद्दृष्ट्या वेदे किमपि अस्ति तद्दृष्ट्या तादृष्ट्या एव तत्र भगवान् अपि लीलां करोति। एतत् नास्ति न्यूस् रिपोर्ट् तादृशेन नास्ति। न्यूस् रिपोर्ट् वार्ता न्यूस् रिपोर्ट् कृते किं भवति, ते घटना दृष्ट्वा लिखन्ति। पुराणाः तादृशाः न लिखितानि, तादृशेन न लिखितानि। अनादिकालतः यत्किमपि कथा भवति तादृशेन एव लीला अपि भवति। अतः ते सर्वे तानि सर्वाणि अपि पुराणानि अपौरुषेयाणि एव भवन्ति। एवं चेत् महाभारतम् अनन्तरं रामायणम् अपि नाम स्वबुद्ध्या तत्र महर्षिणा वाल्मीकिना न लिखितं, वेदव्यासेन महाभारतमपि स्वबुद्ध्या न लिखितं, तर्हि तस्यापि अपौरुषेयत्वं कल्पनीयं वा? तस्यापि अपौरुषेयत्वं वक्तुं शक्यते? महाभारतस्यापि विरचनं कृतं शिला वेदव्यासेन। किं भवति, पुराण इतिहासाः कति श्लोकानि सन्ति? शतकोटिश्लोकानि सन्ति। ततः किञ्चित् कलियुगकृते यानि कानि श्लोकानि नीत्वा ग्रन्थं कृतवान्। तदपि तन्मात्रमेव कृतवान्। वेदव्यासः किं कृतवान्, अधिकानि कर्मप्रतिपादक श्लोकानि एव नीत्वा महाभारतं कृतवान्। तदर्थमेव सः भर्त्सनं शिला नारदस्य भर्त्सनं प्राप्तवान्। तदर्थम् एकमपि श्लोकं तेन न परिवर्तितं नापि कल्पितं, सर्वमपि तत्र नीत्वा एव लिखितं। तदेव तत् निरूपणं सम्यक् रूपेण तत्र कृतमस्ति। अतः बहु अन्य मतः श्रील शङ्कराचार्यस्य मुख्यकार्यं किमस्ति, बौद्धसिद्धान्तस्य खण्डनं। तदर्थमेव सः प्रच्छन्नबौद्धम् एव पाठितं तेन। तदर्थं किम् आवश्यकं तदेव तेन स्वीकृतं। केवलम् उपनिषदः तत्रापि अभेदवाक्यानि एव नीत्वा सः सिद्धान्तं कृतवान्। यदि भवान् सम्यक् रूपेण सर्वग्रन्थानि नीत्वा सर्वग्रन्थेषु उत्तमग्रन्थः श्रेष्ठग्रन्थः एम्परर् इत्युक्ते चक्रवर्ती कः, कस्य प्रामाण्यं सर्वश्रेष्ठं, तत् विचारं करोति चेत् ततः भवान् सम्यक् रूपेण किमपि कार्यान्तरेण एव शङ्कराचार्येण तत् कृतमस्ति। तस्यापि कोऽपि दोषः नास्ति। कार्यप्रयोजनम् अन्यमस्ति। ततः वैष्णवाचार्याः आगतवन्तः, ते अपि ततः अपि ऊर्ध्वं सिद्धान्तं दत्तवन्तः तेन। एतत् सम्यक् रूपेण पठितव्यम्, आद्यन्तविचारणं करणीयं, ततः निर्णयं कर्तुं शक्नुवन्ति। धन्यवादः। मम एकः प्रश्नः अस्ति महोदय। प्रीतिसन्दर्भे मोक्षविषये पुनः प्रीतिसन्दर्भे अस्ति वा तत्पूर्वमेव तद्विषयः आगच्छति वा? तत् प्रीतिसन्दर्भे एव भवति विचारः। इतोपि पूर्वमपि किञ्चित् भवति। सम्यक् विचारः प्रीतिसन्दर्भे एव भवति। मोक्षम् इत्युक्ते किम्? आत्यन्तिकदुःखनिवृत्ति, आत्यन्तिकसुखप्राप्ति, एतदेव मोक्षः भवति। आत्यन्तिकदुःखनिवृत्ति, आत्यन्तिकसुखप्राप्ति किं भवति? तत् केवल कैवल्यं भवति।
कैवल्यं नास्ति, ब्रह्म ऐक्यमेव आत्यन्तिकसुखप्राप्तिः भवति इति केऽपि वदन्ति, केचन जनाः वदन्ति। किन्तु सम्यक् विचारं करोति चेत् कैवल्यतः अपि बहु सम्यक् सहस्रगुणाधिकं सुखम् आनन्दः कुत्र भवति? भक्त्यां भवति। तद् सम्यक् विचारं कृतवन्तः तत्रापि तत्र प्रीतिसन्दर्भे द्रष्टव्यम्। नाम प्रयोजनं मोक्ष न प्रयोजनं प्रीति इति, भगवत्प्रीति इति। कैवल्यं नास्ति अस्माकं प्रयोजनं, ततः अपि कैवल्ये यत्किमपि आनन्दः भवति तत् केवलं भक्तिसागरे एकः बिन्दुः भवति, एकः बिन्दुः अपि न भवितुम् अर्हति। कैवल्यतः यत्किमपि आनन्दः, यः कः आनन्दः भवति तत् केवलं किं भवति? भक्तिसागरे, भक्तिसागररूपेण भक्तितः यत्किमपि यः कः अपि आनन्दः भवति तत् सागरः भवति। तस्य सागरे केवलम् एकः बिन्दुः अपि कैवल्यप्राप्ति। यदा कदापि भवान् सुषुप्त्यां गच्छति, गाढनिद्रां गच्छति, ततः किमपि यः कः अपि आनन्दः भवति तदेव कैवल्यं। ततः अपि सहस्रकोटिगुण अधिकं भवति भगवत्प्रीति, भगवत्प्रेम, कृष्णप्रेम। तस्य निरूपणं बहु सम्यक् रूपेण कृतम्। अन्यग्रन्थेषु अपि अन्य सन्दर्भेषु अपि बहु रुचिकरविषयम् अस्ति। अत्र सर्वे अपि पठन्तु, बहु आवश्यकग्रन्थः, सर्वत्र अपि तत् प्रचलनीयं। जीवानां कृते एतत् बहु आवश्यकग्रन्थः। नो चेत् जीवानाम् अद्य अस्मिन् जगति ये के जीवाः सन्ति तेषां कृते यदि अस्य ग्रन्थस्य प्रचलनं न भवति चेत् एतेषां सर्वेषां कृते अन्यायमेव भवति। बहु धन्यवादः। इतोपि किमपि अस्ति चेत् अस्तु, समाप्तम्। छिन्नसंशयाः सर्वे अपि भवतां व्याख्यानेन इति अहं भावयामि। अत्यन्तं सुष्ठु निरूपितं महोदयेन, वेणुगोपाल आचार्येण षट्सन्दर्भविषयः। यद्यपि मम कृते एषः ग्रन्थः पूर्णतया नूतनः, तथापि बहवः नूतनविषयाः अत्र प्राप्ताः, नूतनविषयाणां ज्ञानम् अपि मम अत्र सञ्जातम्। एतस्य सारं वक्तुं मम सामर्थ्यं नास्ति, तस्मात् अहं भरतमहोदयं वदामि, भवान् एव कृपया एतस्य सारं वदतु। यतोहि मम बुद्ध्या अहं किमपि अत्र दोषां किमपि यदि आचरणं करोमि तर्हि तद् मम कृते अपि, ग्रन्थस्य कृते अपि, वक्तुः कृते अपि, श्रोतॄणां कृते, सर्वेषां कृते हानिकारकं भवति। अनन्तरं तत् उक्त्वा केवलं भरतमहोदयमेव वदामि, कृपया भवान् एव एतस्य सारम् उक्त्वा इदम् अग्रे नयतु कार्यक्रमं। भरत्। हरे कृष्ण। अहं प्रयासं करोमि। यदि किञ्चित् अभावः भवति चेत् कृपया परिष्कारं करोतु महोदय, वेणुगोपाल महोदय। तर्हि भवान् उक्तवान् प्रथमतः, एकनिमिषः, हरे कृष्ण। तर्हि षट्सन्दर्भविषये प्रथमतः सन्दर्भः अर्थात् किम् एतद्विषये भवान् निरूपितवान्। जीवगोस्वामी पाद षड् गोस्वामिनः तस्मिन् भवतः तस्य बहवः ग्रन्थाः सन्ति। तस्मिन् एकः ग्रन्थः षट्सन्दर्भः इति बहु सम्यक् रीत्या सः सिद्धान्तः तत्र निरूपितवान्। षट्सन्दर्भः अर्थात् षड् ग्रन्थाः
सन्दर्भ इति कथितं। सन्दर्भस्य अर्थः किम् इति, सन्दर्भस्य अर्थः गूढार्थप्रकाशनम् इति। प्रथमतः गूढार्थस्य प्रकाशनं प्रकाशकरणीयं, तस्य विषय सारोक्ति श्रेष्ठता तथा सारोक्ति श्रेष्ठता, गूढार्थस्य प्रकाशश्च सारोक्ति श्रेष्ठता किल गुरुजी? सारोक्ति श्रेष्ठता तथा नानार्धवत्वं वेद्यत्वं, नानार्धवत्वं वेद्यत्वं, गूढार्थः सारोक्ति नानार्धवत्वं वेद्यत्वं, नानार्थत्वं वेद्यत्वं। तत् लक्षण अस्ति, सन्दर्भश्च लक्षण। तस्मात् गूढार्थः, गूढार्थः कस्य गूढार्थः? मूलग्रन्थस्य गूढार्थः। मूलग्रन्थः किं? तत्तु भागवत एव। भागवतस्य गूढार्थः तत्र निरूपितं सम्यक् रीत्या। तस्मात् षट्सन्दर्भस्य अपरनाम अस्ति भागवतसन्दर्भः इति। सर्वग्रन्थेषु श्रेष्ठग्रन्थः अस्ति भागवत। चक्रवर्ती इव प्रमाणं, सर्वग्रन्थस्य श्रेष्ठप्रमाणं। श्रेष्ठप्रमाणम् इत्युक्ते प्रमाणानि बहवः सन्ति, 10 प्रमाणानि तत्र निरूपितानि जीवगोस्वामिना। जीवगोस्वामी 10 प्रमाणानि नीत्वा, आमां 10 प्रमाणानि कथितं। तत्र 10 प्रमाणेषु शब्दप्रमाण मूलप्रमाण अस्ति। शब्दप्रमाण अर्थात् प्रमादिदोषरहितः प्रमाण यदस्ति तद् शब्दप्रमाण इति। तत्तु वेदशास्त्रे एव शब्दप्रमाण इति वर्तते। तत्र वेदप्रमाणेषु महोदय किमपि वक्तुमिच्छति वा? शब्दप्रमाणेषु वेदप्रमाणेषु वेदप्रमाणः सर्वोत्तमः, तदेव शब्दप्रमाण। अन्यग्रन्थानि अपि बहवः सन्ति अन्यधर्मेषु वा, परन्तु वेद एव किमर्थम् इत्युक्ते तत्तु भगवतनिरूपितं, भगवन्निश्वास एव तत्र मूलः। तस्मात् वेद महोदय अत्र अहम् उक्तवान् ब्रह्मादिदोषरहितः वचः शब्दः, तत् केवलं सः वेदः भवति। कथं भवति तत् अहं न उक्तवान्, तत्र ग्रन्थे द्रष्टव्यम् इति उक्तवान्। ब्रह्मादिदोषरहितः इदानीं मम दोषः अभवत् इदानीं। कथं वेदः एव शब्दः प्रमादिदोषरहितः वचः कथं भवति, तत् निरूपणम् अहं न कृतवान्। तत्र ग्रन्थे वर्तते। यदि भवन्तः सर्वे इच्छन्ति चेत् तद् ग्रन्थं पठितव्यम्। सत्यं। तत्तु तदनन्तरं वेदेषु 4 वेदः वयं सर्वं जानन्ति। तत्रापि यजुर्वेदस्य एव विभक्तिं कृत्वा वेदव्यासमुनिना तत्सर्वं दुष्पूरत्वात् दुरधिगमार्थत्वात् इत्युक्ते वेदस्य अर्थः कति समत्या बहवः भवन्ति। ततः इतोपि वेदस्य प्रचलनं सम्यक् रूपेण नास्ति। बहवः अंशाः इदानीं न लभ्यन्ते। अतः वेदस्य स्थाने वयं इतिहासपुराणानि स्वीकृतानि। अतः इदानीम् अस्माकं प्रमाणं किं भवति? वेदस्य स्थाने इतिहासपुराणानि स्वीकृतानि। अतः इतिहासपुराणानि एव सर्वश्रेष्ठप्रमाणानि इति वक्तुं शक्नुवन्ति। केन आधारेण?
इतिहासपुराणाभ्यां वेदं समुपब्रह्मयेत् इति अपि कथितमस्ति शास्त्रे। अतः पुराणानि वेदानां रिप्लेस्मेंट वेदानां अन्य आल्टर्नेटिव् मीन्स् भवन्ति, इतिहासपुराणानि भवन्ति। अतः इतिहासपुराणेषु तत् अनन्तरं किं कर्तव्यम्, इतिहासपुराणानि वेदानां समुपब्रह्मणं कर्तुं शक्नुवन्ति। कथं कुर्वन्ति? पुराणानि अपि वेदाः भवितुम् अर्हति। वेदाः प्रथमं यः कोऽपि अपि वेदस्य अर्थं विस्तारं कर्तुम् इच्छति चेत् सः अपि वेदः एव भवितव्यं, तद् आवश्यकम् एक्चुअली। अतः एव आवश्यकं, तदर्थमेव इतिहासपुराणानि अपि वेदाः भवन्ति इति निरूपणं कृतम्। इतोपि ते चत्वारः वेदाः तः अपि भिन्नानि भवन्ति इति अपि निरूपितम्। अस्तु। तदनन्तरं भागवत किमर्थं श्रेष्ठग्रन्थं, तत्तु गायत्री व्याख्याने एव उपसंहार आरम्भन्याय इति उक्तवान् किल उपक्रम उपसंहार न्यायेन श्रीमद्भागवतस्य विषयं किं भवति, गायत्री मंत्रस्य परिभाषा एव भवति। गायत्री मंत्रस्य गायत्री भाष्यरूपं भवति। श्रीमद्भागवतं किम् अस्ति, गायत्री मंत्रस्य भाष्यमेव भवति इति वक्तुं शक्नोति। कथं वक्तुं शक्नोति? श्रीमद्भागवतस्य आरम्भे कः श्लोकः अस्ति, जन्माद्यस्य यः गायत्री मंत्रः एव। अन्त्ये अपि उपसंहारे अपि किं भवति, केन भाषितो अस्मिन् श्लोके अपि वयं द्रष्टुं शक्नुमः। सः श्लोकः अपि गायत्री मंत्रः एव। अतः उपक्रमे गायत्री मंत्रः एव वर्तते, उपसंहारे अपि गायत्री मंत्रः एव वर्तते। अतः उपक्रम उपसंहार न्यायेन संपूर्ण ग्रन्थं किं भवति, गायत्री मंत्रस्य एव भाष्यरूपं भवति इति वक्तुं शक्नुवन्तः। तद् तादृशेन भागवतं गायत्री मंत्रः कः, गायत्री मंत्रः मूलमन्त्रः। सर्वमन्त्रान् प्रति सा गायत्री मूलमन्त्रः भवति। तदर्थमेव श्रीमद्भागवतं सर्वग्रन्थानां सर्ववेदानां साररूपः भवति। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतम् इति निगमकल्पतरोर्गलितं फलम्। एतद् भागवतं किं भवति, सर्ववेदानां वृक्षात् किमपि गलितं फलं किं भवति, तद् भागवतं भवति। किमर्थं तद् भागवतं गायत्री मंत्रस्य भाष्यरूपं, ततः एव। समीचीनं। तदनन्तरं भक्तिविषये श्रीकृष्णस्य विषये पुनः भागवतस्य अभिधेय किम्? ततः अहं किं वक्तवान्, श्रीमद्भागवतस्य विषयः कः, श्रीमद्भागवतस्य विषयः श्रीकृष्णः। कथं वक्तुं शक्नुवन्तः, श्रीमद्भागवतस्य वक्ता कः, श्री सुखदेव गोस्वामी। तस्य हृदय परिशीलनद्वारेण अपि वयं वक्तुं शक्नुवन्तः श्रीमद्भागवतस्य विषयः श्रीकृष्णः इति। तस्य निरूपणमपि तत्त्वसन्दर्भे एव कृतं। तदपि श्रोतारः सर्वे द्रष्टुं शक्नुवन्तः। इतोपि श्रीमद्भागवतस्य ग्रन्थकर्ता कः, सः वेदव्यासः। तस्य हृदय परिशीलनद्वारा अपि वयं वक्तुं शक्नुवन्तः। तस्यापि हृदय परिशीलनेन किं निरूपितं, भागवतस्य विषयः श्रीकृष्णः इति एव निरूपितं। श्रीकृष्णः कीदृशेन उपासकः प्राप्नोति, श्रीकृष्णं उपासकः भिन्न भिन्न रूपेण प्राप्नुं शक्नुवन्ति। कीदृशेन, ब्रह्मरूपेण, परमात्मरूपेण, भगवद्रूपेण।
तो तद् कीदृशं कथं कथं श्रीकृष्णः ब्रह्म भवति भगवान् भवति, तो तद् विस्ताररूपेण अन्यग्रन्थे अन्यसन्दर्भेषु निरूपितमस्ति। तदर्थमेव भगवत्सन्दर्भः, परमात्मसन्दर्भः, कृष्णसन्दर्भः इति वर्तन्ते। तो अन्यत्रयः सन्दर्भाः सन्ति। समीचीनं समीचीनं। तत्तु बहु अतः अन्यसन्दर्भः पञ्चमः सन्दर्भः भक्तिसन्दर्भः, तत्र श्रीकृष्णस्य अभिधेयम् इत्युक्ते आवश्यककर्तव्यं। सो अवश्यकर्तव्यं कार्यम् इति अभिधेयम् इति वदन्ति। तत् किं भवति? तद् भक्ति, तत् श्रवणरूपादिभक्ति। तो श्रवणादिलक्षणा भक्ति एव, साक्षात् भक्ति एव अभिधेयम् इति भक्तिसन्दर्भे निरूपितमस्ति। ततः तस्य अभिधेयस्य किं प्रयोजनं भवति? तत् प्रीतिः, श्रीकृष्णप्रेम, तत् कुत्र अस्ति, तत् कुत्र निरूपितमस्ति, तत् प्रीतिसन्दर्भे भवति इति षट् सन्दर्भाः विषयाः सन्ति। षट् सन्दर्भानां विषयः एतादृशरूपेण अस्ति। समीचीनं, बहु समीचीनम्। अर्थात् यत्र गूढार्थविषयस्य प्रवेशमेव गूढार्थमस्ति। बहवः विषयाः सन्ति तत्र। इतोपि एकघण्टापर्यन्तं यदि वयं शृणुमः चेदपि विषयनिरूपणं न भविष्यति इति अहं प्रायः ज्ञातुं शक्यते। तर्हि तुषार बंदोपाध्याय महोदय अपि अस्ति अत्र। महोदय किमपि एकवाक्येन किमपि वक्तुम् इच्छति वा? क्षमन्तां, मया किञ्चित् विलम्बेन आगतं, कुत्रचित् व्यापृतः आसम्। धन्यवादः महोदय। किमपि तथापि 5-10 निमेषपर्यन्तं मया श्रुतं यत् किमपि प्रचलति तत्र। षट्सन्दर्भः, अयं तु अतीव गरिष्ठतमं विषयम् अस्मान् कृते। तथापि कर्णमधुरं तु भवति एव, श्रवणेन आनन्दं मया प्राप्तं। नमो नमः। अयमेव वेणुगोपालदासः येन पुस्तकादिकं विरचितवन्तः खलु? संस्कृत नास्ति महोदय, इदानीं किमपि न लिखितम्। इदानीं लिखन् अस्ति, अग्रे भविष्यन्ति, कर्तुम् इच्छामि, कुर्वन्नपि अस्मि इदानीं। समीचीनं। मया श्रुतं यतोहि 25 दिनाङ्के मया वृन्दावने गन्तव्यं, पुनश्च अद्य वल्लदेव पूर्णिमा अस्ति, तस्मात् कारणात् किञ्चित् व्यापृतः आसम्। तथापि किञ्चित् मया श्रुतं 10 निमेषपर्यन्तं। भरतचन्द्र महोदय तु अयं 7 दिवसात्मकं संस्कृत महायज्ञं तत्र प्रचलति, सः कारयन्ति। तत्र बहवः जनाः आगच्छन्ति, भिन्नभिन्नविषयेषु प्रवचनानि प्रददाति इति दृष्ट्वा मोदशी आनन्दं भवति। भवतु नमो। धन्यवादः। नमो नमः। हरे कृष्ण। तर्हि इदानीम् उपसंहारमः। किञ्चित् सर्वं भवत् इदानीम्, अर्थात् शान्तिपाठेन सह उपसंहारं कर्तुं शक्यते। शान्तिपाठ अहं वृन्दावनेश्वरी माताजीनं कृपया शान्तिपाठं करोतु इति प्रार्थये। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहि, तेजस्वी नावधीतमस्तु मा विद्विषावहि। ॐ शान्तिः शान्तिः शान्तिः।
हरे कृष्णा कृष्णा कृष्ण कृष्णा कृष्ण हरे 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 राम हरे हरे राम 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 हरे हरे। सर्वेषां कृते पुनः धन्यवादः भूरिशः। कृपया श्वः अपि आगच्छन्तु। श्वः कार्य वक्ता अस्ति श्रीमान् वासुघोष। वासुघोष। आम्, श्रीलप्रभुपाद विचारेण सः वदन्ति। कृपया सर्वे आगच्छन्तु पुनः। आगत्य अस्माकं कृते उत्तेजना अपि ददातु। धन्यवादः पुनः वेणुगोपाल प्रभु। हरे कृष्ण। धन्यवादः। धन्यवादः। हरे कृष्ण प्रभुजी, श्वः आम्। रामायण संस्कृतमिति। ओ क्षम्यतां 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 पुनः। श्वः न, परश्वः तद् विषयः अस्ति। श्वः तु रोहित शर्मा जी वदति रामायणे संस्कृतं। क्षम्यतां रोहित। कापि चिन्ता नास्ति। यदि तेषां प्रथमं मम अनन्तरं चेदपि कापि समस्या नास्ति। न न न तथा न। न सर्वं सिद्धं तथैव स्थापितमस्ति, तस्मात् भवतः एव। श्वः तु रामायणे संस्कृतम् इति बहु विस्मय विचारमपि अस्ति। पश्यामः। मम तु बहु किम् अस्ति इति एकः विचारमपि अस्ति मम मनसि। तस्मात् सर्वेषामपि कृपया श्वः अपि आगच्छन्तु। तर्हि उपसंहारः इदानीम्। अस्तु, तर्हि धन्यवादः सर्वेषां कृते। हरे कृष्ण। हरे कृष्ण। धन्यवादः। हरे कृष्ण। हरे कृष्ण महोदय। हरे कृष्ण।